पुरुष सूक्तम। ओम श्री गुरुभ्यो नमः। हरिः ओम। तच्छयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शर्णो अस्तु द्विपदे संचतुष्पदे। ओम शांति शांति शांति। हरिः ओम। सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो भृत्वा अत्तिष्ठत् दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उतामृतत्तशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोज्यायागश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपाद ऊर्ध उदयित् पुरुषः पादोऽस्येहाभवत् पुनः ततो विश्वं वक्रामत् शासनान् शने अभि तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्तरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा आ देवा यज्ञमतन्वत वसन्तो अस्याशीराज्यं ग्रीष्म इद्म शरद्धविः सप्त्यासासन् परिधयः त्रिसप्तः समिध कृताः देवा यद्यज्ञन्तन्वान अवध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त शाद्दाश्विषयस्य जे तस्माद् यज्ञात् सर्वहुतः संहृतं पृषदाज्यम् पशुगत्स्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च जे तस्माद् यज्ञात् सर्वहुतः ऋचः सामानि यज्ञिरे छन्दागुंसि यज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त ये केचो भयादतः गावोह जग्गिरे तस्मात् तस्मात् जाता अजावयः यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्य को बाहु का भूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरु तदस्य यद्वैषः पद्भ्यां गुं शूद्र अजायत चंद्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्या आशीदन्तरिक्षं शीर्ष्णौ द्वौ समवर्तत पद्भ्यां भूमिदिश श्रोत्रात् तथा लोकागम अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शत्रुत्पद्विद्वन् प्रदिशश्च तस्रः त्वमेवं विद्वानमृत इह भवति नान्यः पन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानशसन्ते यत्र पूर्वे श्राद्धा सन्ति देवाः अद्भ्यं सम्भूत पृथिव्यैरशा च विश्वकर्मणः समवर्तताधि तस्वत्त्वष्टा विदधद्रूपमेति
तत्पुरुषस्य विश्वमाजानमग्रे विदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधशः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नम रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्त देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे रेश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्रानिरूपम् अश्विनो व्यक्तम् इष्टं मनिषान् अमं मनिषान् सर्वं मनिषान् ॐ तच्चयोरावृणीमहे गातीयज्ञाय गातीयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं संगनो अस्तु द्विपदे संचतुष्पदे ॐ शान्ति शान्ति शान्तिः हरिः ॐ।